नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। महाराष्ट्रस्थानस्य औरङ्गेबस्य शवकुटीरं निवारणीयमिति आവശ്യം शक्तं जातं न्यायनिदेशः क्लेशतां ददाति इति मुख्यमन्त्री देवेन्द्र फडणवीस्। शवकुटीरम् आर्कियोलजिकल् सर्वे ऑफ इंडिया संस्थायाः अधीनतायां भवति। दायित्वानुसारं शवकुटीरस्य निवारणाय दक्षिणपक्षसर्वकारः पाकिस्तानाय शिरोपीडा इव बलूचिस्तान विमोचनसेना रेलयाने बन्धनं कृत 4 जनान् मुक्तवन्तः। पाक सेनया अधीनतायां नीत बलूच नेतॄणां मुक्तिः एव एतेषाम् आवश्यकता। सङ्घटनम् अधुनापि अनुवर्तते। 20 पाक सेनाङ्गैः साकं 40 जनाः मृतवन्तः। अनन्तपुरी यागशाला भवितुम् इतः परम् एकं दिनं केवलं भवति। आटुगाल् अम्बायै नैवेद्यसमर्पणाय सज्जता अन्तिमस्तरे भविष्यति। अनन्तपुर्याम् अद्य अपराह्नतः यातायातनियन्त्रणं दर्शनसायुज्यतायै चोटानिकर मकन्तुळल् कार्यक्रमः अपि अद्य। रष्या यूक्रेन प्रयुद्धे 30 दिनपरिधौ भूषुण्डिप्रयोगनिरासाय सिद्धतां प्राकट्य यूक्रेनस्य सिद्धता प्राकटनं सौदी मध्ये प्रवृत्ता चर्चायां भवति। यूक्रेनस्य सिद्धता प्राकटनात् स्थगयितसेनासाहाय्यम् आर्थिकसाहाय्यं च इतः परं पुनഃस्थापयिष्यति इति अमेरिका अपि स्वमतं व्यक्तयति स्म। वार्ताः विस्तरेण। भारतेन आर्थिकसाहाय्यं कृत्वा प्रसारित 20 पद्धतयः राष्ट्राय समर्प्य प्रधानमन्त्री नरेन्द्रमोदी तथा मौरीशियस् प्रधानमन्त्री नवीन चन्द्र रेङ्गलू च MSME समुद्रशिक्षणं प्रशासनपरिष्कारः एवं विविधमण्डले राष्ट्रद्वयमपि सहकारिभावेन कर्मसज्जताम् अनुवर्तितुम् अनेन धारणा सञ्जाता। भारतेन दर्शित अनुकूलतायै ऋणी भवति इति रेङ्गलू अवदत्। राष्ट्रसन्दर्शनाय मौरीशियस् प्रधानमन्त्रिणं नरेन्द्रमोदीजी अपि भारतं प्रति स्वागतीकृतमस्ति। दहल्यां केन्द्रवित्तमन्त्री निर्मला सीताराम महाभागे मेलनं कृत्वा केरला मुख्यमन्त्री पिणराई विजयन् वयनाड पुनरधिवासं विഴിഞ്ഞം एवं अनेके विषये आसीत् चर्चायां। विविधमण्डले अपि इतोपि केन्द्रसाहाय्यं परिपृष्ट्वा प्रवृत्तचर्चायाम् आशाकर्मकराणां समस्या मुख्यमन्त्रिणा पुरस्तापितः। समयेव वित्तमन्त्रिणा साकं प्रवृत्ता चर्चा अनौद्योगिकरीत्या आसीदिति प्रशासनविभागात् सूचितमस्ति। विजयन् केन्द्रवित्तमन्त्री निर्मला सीताराम वर्याय साकं मेलनं कृतम्। मेलने राज्यपालः राजेन्द्र अर्लोकर् देहलिस्थ केरलप्रतिनिधि KV തോമസ് च सन्निहितौ आस्ताम्। विविधमण्डले इतोपि धनसहायम् अनुवदितं तदा राज्यस्थसर्वकारस्य आवश्यकताम् उन्नीयमासीत् चर्चा। केन्द्रस्य विविधपद्धतिनिराकरणे अप्राप्यं धनम् अनुवदितम् इतर केरलस्थ विकासपद्धतिसम्बन्धि अनुकूलतां निमित्तं च मुख्यमन्त्री आवश्यकतां स्पष्टीकृतवान्। केरलस्य आवश्यकतायाम् इतोपि इतर चर्चानिमित्तं सिद्धतां दर्शितवती निर्मला सीताराम। केरला हाउस मध्ये सज्जीकृत अल्पाहारं खादित्वा एव वित्तमन्त्री प्रतिज्ञावर्तिता। किन्तु समये एव आशाकर्मकराणां विषये मुख्यमन्त्री चर्चा न कृतवान्। आशाजनेभ्यः वेतनवर्धनाय आयुष्मान् भारत सम्बन्धि यद् अवशिष्टं धनमासीत् पूर्वमपि केरलाय समर्पितमस्ति इति केन्द्रस्वास्थ्यमन्त्री JP नड्डा संसत्सभायां व्यक्तयति स्म। वार्तादलं जनम्। पाकिस्तानाय शिरोपीडा इव बलूचिस्तान विमोचनसेना पाकसेना इतोपि आक्रमणं कर्तुं समरमुखमार्ग आगच्छेत् तर्हि शक्तियुक्तरीत्या प्रत्याघातं सम्मुखीकर्तुं सिद्धः भवेत् इति बलूचिस्तान विमोचनसेना सम्बन्धि वार्तांशान् सूचयति। बलूच लिबरेशन आर्मी पक्षेन सूचितमस्ति यत् 30 पर्यन्तं पाक सेनाङ्गान् मारितमस्ति इति। पाक सेनया अधीनतायां नीत बलूच नेतॄणां मुक्तिः एव एतेषाम् आवश्यकता। सङ्घटनम् अधुना अपि अनुवर्तते। सङ्घटने एतावता 30 पाक सेनाङ्गैः साकं 40 जनाः मृतवन्तः।
റഷ്യ യുക്രൈൻ പ്രയുദ്ധे 30-दिनपरिधौ भुशुण्डिप्रयोगनिरासाय सिद्धतां प्राकट्य യുക്രൈനस्य सिद्धता प्राकटनं सौदी मध्ये प्रवृत्ता चर्चायां भवति യുക്രൈനस्य सिद्धता प्राकटनात् सकैदसेनासाहाय्यम् आर्थिकसाहाय्यं च इतः परं पुनഃस्थापयिष्यति इति अमेरिका अपि स्वमतं व्यक्तयति स्म विषयसम्बन्धी रष्या निदेशमेव इतः परं निर्णायकमिति US स्टेट् सेक्रेटरी मार्को रूबियो अवोचत् चर्चानुवर्तनाय डोनाल्ड ट्रम्प व्लादिमीर् सेलेन्स्किनम् अमेरिकां प्रति स्वागतीकृतमस्ति. The last visit you saw at the Oval Office, and so that's a total ceasefire. Ukraine has agreed to it, and hopefully Russia will agree to it. We're going to meet with them later on today and tomorrow, and hopefully we'll be able to wipe out a deal. But I think the ceasefire is very important. If we can get Russia to do it, that'll be great. If we can't, we just keep going on, and people are going to get killed. Lots of people. अनन्तपुरे यागशाला भवितुम् इतः परम् एकं दिनं केवलं भवति आटुकल् अम्बायै नैवेद्यसमर्पणाय सज्जता अन्तिमस्तरे भविष्यति अनन्तपुर्याम् अद्य अपराह्नतः यातायातनियन्त्रणं भवति समये एव चोट्टानिक्केरे मकन्तोळल् अनुष्ठानाचारं समर्प्य भक्तसहस्राधिकाः मध्याह्ने 2 देव्याः मुख्यद्वारम् उद्घाटयति सर्वाभरणविभूषितां चोट्टानिक्केरे अम्बां दर्शयितुं प्रतीक्षायां भवति भक्ताः महाराष्ट्रस्थानस्य औरङ्गसेबस्य शवकुटीरं निवारणीयमिति आवश्यं शक्तं जातं न्यायनिदेशः क्लेशतां ददाति इति मुख्यमन्त्री देवेन्द्र फडणवीस् अवदत् शवकुटीरम् आर्कियोलजिकल् सर्वे ऑफ इण्डिया संस्थायाः अधीनतायां भवति दायित्वानुसारं शवकुटीरस्य निवारणाय दक्षिणपक्षसर्वकारः अपि समरमुखमागतमस्ति मुण्डके चूरल्मला स्थानस्य दुरितबाधितेभ्यः 300 रूप्यकाणि धनसाहाय्यं स्थगयित्वा मासचतुष्कं सञ्जातमस्ति नवमासपरिधौ धनसाहाय्यं दातुम् अनुमतिं दत्तमासीत् सर्वकारः किन्तु मासत्रयं केवलं धनं प्राप्तमस्ति विशदांशान् प्रति दुरितबाधितपरिवारे प्रायः पूर्तीकृत अङ्गद्वयाय 300 रूप्यकाणि ददाति इति सर्वकारे पक्षात् पूर्वमेव सूचितमासीत् 300 रूप्यकाणि नवमासपरिधौ दातुमासीत् एतत् सम्बन्धी प्रशासनपक्षनिर्णयः किन्तु मासचतुष्कात् धनं न प्राप्नुवन्ति इति दुरितबाधिताः व्यक्तयन्ति ഗവൺമെന്റ് പ്രഖ്യാപിച്ച 300 രൂപ മാസം മുഴുവനായി വെച്ചിട്ടും 3 മാസം മാത്രമാണ് ലഭിക്കുന്നത്. ഈ എല്ലാ ആൾക്കാരും ഭയങ്കര ദുരിതത്തിലാണ് ജീവിക്കുന്നത്, ദുരിതം അനുഭവിച്ചുകൊണ്ടിരിക്കുകയാണ്. समये एव दुरितबाधितेभ्यः क्रियमाण टौन्शिप् पद्धति निमित्तं शिलास्थापनम् अस्य मासस्य 27 दिनाङ्के करिष्यति पद्धत्यानुसारं दुरितबाधितेभ्यः 7 सेण्ट् भूसम्बन्धी नो चेत् 5 लक्षपर्यन्तं रूप्यकाणि वा अनुवदन्ति पुनरधिवाससम्बन्धी सम्मतिपत्रदानाय मार्च् 24 दिनाङ्कपर्यन्तं कालपरिधिः अपि अनुवदितमस्ति किन्तु एतद् अङ्गीकर्तुं न शक्नुवन्ति इत्येव दुरितबाधिताः सूचितवन्तः 10 सेण्ट् भूसम्पत्ति नो चेत् 40 लक्षधनम् अपेक्षितमस्ति इत्येव दुरितबाधितानाम् अपेक्षा वार्तादलं जनम् व्याज आधार पत्र निर्मिति केन्द्रं ज्ञातुं रक्षिपुरुषाः परिशोधनां सुदृढं कृतमस्ति अनधिकृतरीत्या बङ्ग्लादेशदेशात् समागतेभ्यः व्याजरीत्या आधार पत्रस्य निर्मितीकरणं पेरुम्बावूरु स्थाने प्रचलति इत्येव एतत् सम्बन्धी वार्तांशः നുഴഞ്ഞുകയറ്റക്കാർ
मनोरञ्जकपर्यटनरङ्गे महाकुम्भमेळा महत्तरं शिक्षा एव प्रदत्तमस्ति इति केन्द्रमन्त्री सुरेश गोपी। उत्तरप्रदेशस्य GDP विकासः अनुचितम् इति दर्शितजनेभ्यः कार्यमिदम् आश्चर्यकरं भवति, किन्तु मनोरञ्जकपर्यटनमण्डलस्य गणनां सूचयति महाकुम्भमेळा 12 वर्षेभ्यः परिधौ केवलं करणीयमित्येव। एतत् सम्बन्धि सर्वमपि राष्ट्रस्य आर्थिकविकासाय साहाय्यकरं भविष्यति इत्येव। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।